एवमुक्त्वा समासीनम् एवमुक्त्वा समासीनम् शिवयोगपरायणम् शिवयोगपरायणम् रेणुकं तं समालोक्य रेणुकं तं समालोक्य बभाषे प्राञ्जलिर्मुनिः भाषे प्राञ्जलिर्मुनिः अगस्त्य उवाच शिवयोगविशेषज्ञा शिवयोगविशेषज्ञा शिवज्ञानमहोदधे शिवज्ञान समस्तवेदशास्त्रादि समस्तवेदशास्त्रादि व्यवहार धुरन्धरा व्यवहार धुरन्धरा आलोक मात्र निर्धोता आलोक सर्व संसारबन्धना सर्वसंसारबन्धना स्वच्छन्द चरितोलास स्वच्छन्द चरितोलास स्वप्रकाशात्मवच्छिव स्वप्रकाशात्मवच्छिव अवतीर्णमिदम् अवतीर्णमिदम् शास्त्रम् अनवद्यम् त्वदाननात् अनवद्यम् त्वदाननात् श्रुत्वा मे मोदते चित्तम् श्रुत्वा मे मोदते चित्तम् ज्योतिः पश्ये शिवाभिधम् ज्योतिः पश्ये शिवाभिधम् अद्य मे सफलं जन्म अद्य मे सफलं गतो मे चित्तविभ्रमः गतो मे चित्तविभ्रमः सञ्जाता पाशविच्छित्तिः सञ्जाता पाशविच्छित्तिः तपांसि फलितानि च तपांसि फलितानि च इदानीमेव मे नीमेव मे जातम् मुनिराजोत्तमोत्तमम् मुनिराजोत्तमोत्तमम् इतः परं मया नास्ति इतः परं मया नास्ति सदृशो भुवनत्रये सदृशो भुवनत्रये शास्त्रं तव मुखोद्गीर्णम् शास्त्रं तव मुखोद्गीर्णम् शिवाद्वैत परं परम् शिवाद्वैतपरं परम् मां विना कस्य लोकेषु मां विना कस्य लोकेषु श्रोतुमस्ति शुभम् श्रोतुमस्ति तप तप शुभम् तपसां परिपाकेन तपसां परिपाके तप सादतः शङ्करस्य प्रसादतः आगतस्त्वं महाभाग आगतस्त्वं महाभाग मां कृतार्थयितुङ्गिर मां श्री श्रीरेणुक उवाच इति स्तुवन्तम् विनयात् इति स्तुवन्तं विनयाद् अगस्त्यं विनयाद। मुनि अगस्त्यं मुनि पुङ्गवम् दृष्ट्या आलो आलोक्य करुणा दृष्ट्या बभाषे स गणेश्वरः बभाषे स गणेश्वरः अगस्त्य मुनिशार्दूला अगस्त्य शिवशास्त्रस्य तां विना शिवशास्त्रस्य कश्रोतुमधिकारवान् कश्रोतुमधिकारवान् कश्रो पात्रं शिवप्रसादस्य पात्रं शिवप्रसादस्य भवाने कोन च परः भवाने कोन च परः इति निश्चित्य कथितम् इति निश्चित्य कथितं मया ते तन्त्रमीदृशम् मया ते तन्त्रमीदृशम् स्थाप्यताम् सर्वलोकेषु स्थाप्यताम् सर्वलोकेषु शिवबोधस्य ईदृशम् शिवबोधस्य साधनं नास्ति कुत्र चेत् साधनम् नास्ति कुत्र चेत् रहस्यमेतत् सर्वज्ञः रहस्यमेतत् सर्वज्ञः सर्वानुग्राहक शिवः सर्वानुग्राह शिवः अवादीत् सर्वलोकानाम् अवादीत् सर्वलोकानां सिद्धये पार्वतीपतिहि सिद्धये पार्वतीपतिः तदिदं शिव तदिदम् शिवसिद्धान्ता सिद्धान्ता सा वेदान्त सर्वस्वम् वेद वेदान्त सर्वस्वम् विद्याचार प्रवर्तकम् विद्याचार प्रवर्तकम् वीरमाहेश्वर ीरमाहेश्वर ग्राह्यम् शिवाद्वैत प्रकाशकम् <च्छिते> शिवाद्वैत प्रकाशकम् परीक्षितेभ्यो दातव्यम् परीक्षितेभ्यो दातव्यम् शिष्येभ्यो नान्यथा क्वचेत् शिष्येभ्यो नान्यथा क्वचेत् एतत् श्रवणमात्रेण एतत् श्रवणमात्रेण सर्वेषां पापसंक्षयः संक्षयः सर्वेषाम् पाप मया भूमौ अवतीर्णम् मया भूमौ शास्त्रस्यास्य प्रवृत्ति तये शास्त्रस्यास्य प्रवृत्तये प्रवर्तय शिवाद्वैतम् प्रवर्तय शिवाद्वैतम् त्वमपि ज्ञानमीदृशम् त्वमपि ज्ञानमीदृशम् इति शिवैक्यस्थलम् ॐ तत्सदिति ॐ <Sess> तत्सदिति <tatsaditi> श्री शिवगीतेषु श्री शिवगीतेषु सिद्धान्तागमेषु सिद्धान्तागमेषु शिवाद्वैतविद्याया शिवाद्वैतविद्याय शिवयोगशास्त्रे शिवयोगशास्त्रे श्रीरेणुकागस्त्यसम् श्री संवादे श्रीरेणुकालस्य संवादे वीरशैव धर्म निर्णये वीरशैव धर्म निर्णये शिवाचार्य विरचिते श्रीशिवयोगी शिवाचार्य विरचिते श्रीसिद्धान्तशिखामणौ श्री सिद्धान्त शिखामणौ लिङ्गस्थलान्तर्गत ऐक्यस्थले लिङ्गस्थलान्तर्गत ऐक्यस्थले स्वीकृत प्रसादि